नमस्ते छात्राः। आदौ प्रार्थनां कुर्मः। वक्रतुण्डमहाकाय वक्रतुण्डमहाकाय सूर्यकोटिसमप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। अद्य वयम् अस्मिन् वीडियो मध्ये किञ्चित् सामान्यज्ञानस्य विषये चर्चां कुर्मः। सामान्यज्ञानम् आङ्ग्लभाषायां जनरल नॉलेज केषां विषये चर्चां कुर्मः? वासराणां नामानि, ऋतवानां नामानि, मासानां नामानि, एतत् त्रयाणां विषये किञ्चित् चर्चां कुर्मः। किन्तु तत्पूर्वं भगवद्गीतायाः पारायणं कुर्मः। भगवद्गीतायाः पारायणानन्तरं वयम् एते जनरल नॉलेज विषये चर्चां कुर्मः। श्वशूरान् सुहृदश्चैव सेनयोरुभयोरपि तान् समीक्ष्य स कौन्तेयः सर्वबन्धूनवस्थितान् कृपया परयाविष्टो विषीदन्नदमब्रवीत्। अर्जुन उवाच दृष्ट्वेमं स्वजनं कृष्ण युयुत्सुं समुपस्थितम् सीदन्ति मम गात्राणि मुखं च परिशुष्यति वेपथुश्च शरीरे मे रोमहर्षश्च जायते गाण्डीवं स्रंसते हस्तात् पक्षैव परिदह्यते न च शक्नोम्यवस्थातुं भ्रमतीव च मे मनः निमित्तानि च पश्यामि विपरीतानि केशव न च श्रेयोनुपश्यामि हत्वा स्वजनमाहवे न काङ्क्षे विजयं कृष्ण न च राज्यं सुखानि च किं नो राज्येन गोविन्द किं भोगैर्जीवितेन वा। वयं वासराणां विषये प्रारम्भं कुर्मः। कति वासरः सन्ति? कति वासराः सन्ति? सप्तवासराः सन्ति। सप्तवासराः सन्ति। 7 days in a week. प्रथमतः वयम् आङ्ग्लभाषायां दिनानां नामानि लिखामः। तदनन्तरं संस्कृतभाषायां नामानि लिखामः। संडे, मंडे, ट्यूसडे, वेडनेसडे, थर्सडे, फ्राइडे, सैटरडे। 7 days a week. संस्कृतभाषायां संडे भानुवासरः, भानुवासरः अथवा रविवासरः, अथवा रविवासरः। संडे भानुवासरः अथवा रविवासरः। मंडे इंदुवासरः, इंदुवासरः। सोमवासरः, मंडे इंदुवासरः सोमवासरः। ट्यूसडे भौमवासरः, भौमवासरः
मंगलवासरः, मंगलवासरः. ट्यूस्डे भौमवासरः, मंगलवासरः. वेन्स्डे सौम्यवासरः, सौम्यवासरः. बुधवासरः, बुधवासरः. सौम्यवासरः, बुधवासरः. वेन्स्डे. थर्सडे बृहस्पतिवासरः, बृहस्पतिवासरः. तव गुरुवासरः. थर्सडे बृहस्पतिवासरः, गुरुवासरः. फ्राइडे भृगुवासरः, भृगुवासरः, भृगुवासरः. शुक्रवासरः, शुक्रवासरः. फ्राइडे भृगुवासरः अथवा भार्गववासरः, शुक्रवासरः. सैटरडे स्थिरवासरः, स्थिरवासरः अथवा शनिवासरः. सैटरडे स्थिरवासरः अथवा शनिवासरः. एते वासराणां नामानि. So I think you got to know the names you got to know the names of the week, correct? So the days of the week in Sanskrit. Anantaram vayam मासानां नामानि ज्ञास्यामः. कति मासाः सन्ति? 12 मासाः सन्ति. There are 12 months, right? So first we will write it in Sanskrit. मासानि नामानि लिखामः. तदनन्तरम् आङ्ग्लभाषायाम् or English calendar. English calendar, how is it, or what are the names in English calendar? We will write it. चैत्र मासः. चैत्र मासानि नामानि चैत्र, वैशाख, चैत्रः, वैशाखः, ज्येष्ठः, आषाढः, ज्येष्ठः, आषाढः, श्रावणः, भाद्रपदः, श्रावणः, भाद्रपदः, आश्वयुजः, आश्वयुजः और आश्विनः is also been called. आश्विनः. Then कार्तिकः, कार्तिकः, मार्गशीर्षः, मार्गशीर्षः, पुष्यः, माघः, फाल्गुनः, माघः, फाल्गुनः. एते 12 मासानां नामानि. चैत्रः, वैशाखः, ज्येष्ठः, आषाढः, श्रावणः, भाद्रपदः, आश्वयुज अथवा आश्विनः, कार्तिकः, मार्गशीर्षः, पुष्यः, माघः, फाल्गुनः. In this, it will be like when we write in English. When we write in English the name, I mean the months, it may change. It may subject to change here and there depending upon the Hindu calendar. It may not be in the same months.
ಅದದೇ ತಿಂಗಳಲ್ಲಿ ಬರುತ್ತೆ ಅಂತಲ್ಲ, ದೇರ್ ಮೈಟ್ ಬಿ ಹಿಯರ್ ಅಂಡ್ ದೇರ್ ಚೇಂಜಸ್, ಬಟ್ ಜನರಲಿ ದೇ ಫಾಲ್ ಡ್ಯೂರಿಂಗ್ ದಟ್ ಟೈಮ್. ಸೊ ಇಟ್ ಈಸ್ ಅರೌಂಡ್ Chaitra Masa will be around March or April. It will be Chaitra Masa. Okay. Then April, May. So this is Vaishakha is April or May. Then Jeshta, May, June. Ashada, June, July. Shravana, July, August. Bhadrapada, August, September. Ashvayuja, September, October. Kartika, October, November. Margashirsha, November, December. Pushyaha, December, January. Maghaha, January, February. Palguna, February, March. So this is how it is. It may change. Itastatah bhavanti. But generally they fall here. In this, 2 months is considered as one Rutu. Shad Ritavaha Santi. Shad Ritavaha. I'll erase this and I'll write it here. Dvadasha Masaha. So then Shad Ritavaha. Shad Ritavaha. Ritavaha ityasya artah seasons iti. Seasons. Summer, winter, rainy. Tadeva. 2 months, one season. So how is it going to happen? Chaitraha, Vaishakaha, Vasanta Rutuhu. Vasanta Rutuhu iti artaha. Vasanta Rutu, Angla Bhashayam Vasanta Rutu, spring season. Spring season. Jeshta Ashada Masau, Vasanta Rutu, Varsha Rutu, Grishma Rutu. Grishma Rutu. Grishma Rutu. Summer. Summer season. Jeshta Ashada, Grishma Rutu, summer. Then Shravana Bhadrapada, Varsha Rutu, which is rainy season. Rainy season. Shravana Bhadrapada, Varsha Rutu, rainy season. Ashvayuja Kartika, Sharad Rutu. Sharad Rutu. Sharad Rutu se artah autumn season. Autumn. Margashirsha, Kartika, Margashirsha and Pushya. Margashirsha, Pushya. Yes. Hemanta Rutu. Hemanta Rutu. Hemanta Rutu ityasya artah pre-winter iti.
snowfall. That's the time when we have snowfall. Pre-winter, hemanta, hima इत्यस्य अर्थः. माघ फाल्गुण शिशिर ऋतु, शिशिर ऋतु, it is winter. एते 12 मासाः षड् ऋतवः. 12 मासानां षड् ऋतवः इति विभजनं कृत्वा चैत्रवैशाखः वसन्त ऋतुः, ज्येष्ठ आषाढः ग्रीष्म ऋतुः, श्रावण भाद्रपदः वर्ष ऋतुः, आश्वयुज कार्तीक शरद ऋतुः, पुष्य मार्गशीर्ष पुष्यः हेमंत ऋतुः, माघ फाल्गुण शिशिर ऋतुः. एते ऋतवानां नामानि. I hope you understood. Artham avagatham iti bhavayami. This, I think, we learned something new. We learned something new and some general knowledge about the months, about the days, about the seasons and other things. Right? So with this, we will end the class today. In the next class, we will come up with some more interesting things, some more nice things, some more new things. Okay? Dhanyavada. Thank you.